नमस्ते इवतु 2ನೇ ಅಧ್ಯಾಯದ 1 ರಿಂದ 50 ಶ್ಲೋಕಗಳು ಅಥದ್ವಿತೀಯೋದ್ಯಾಯಃ ಸಂಖ್ಯಯೋಗಃ ಸಂಜಯಂ ವಾಚ ತಂ ತಥಾ ಕೃಪಯಾಮಿಷ್ಠಮಶ್ರುಪೂರ್ಣಾಕುಲೇಕ್ಷಣಂ ವಿಶೀದಂತಮಿதம் ವಾಕ್ಯಮವಾಚ ಮಧಸೂದನಃ ಶ್ರೀ ಭಗವಾನುವಾಚ कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यमकीर्तिकरमर्जुन क्लैव्यं मास्मगमः पार्थनैतत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं परन्तप अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इशुभिः प्रतियोत्स्यामि पूजार्हवरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो लोके हत्वार्थकामास्तु गुरूनि हैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मः कतरन्नो गरीयो यदि वा जये नो जयेयुः यानेव हत्वा नजिजीविषामस्तेव स्थिताः प्रमुखेधार्तराष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयः न हि प्रपश्यामि ममापनुद्याद्यच्छोकमुच्छोषणमिन्द्रियाणाम् भूमा वसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यं सञ्जयोवाच एवमुक्त्वा हृषि केशं गुडाकेशः परन्तप नयोत्स्य इति गोविन्दमुक्त्वा तूष्णीं बभूवः तमुवाच हृषिकेशः प्रहसन्नि भारत सेनयोरुभयोर्मध्ये विशीदन्तमिदं वचः श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासू न गतासूंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातुनासं न त्वं ने मे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रास्पर्शास्तु कौन्तेयशीतोष्णसुखदुःखदाः आगमापायिनो नित्यास्तां स्थितिक्षस्वभारत यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्वनयोस्तत्त्वदर्शिभिः अविनाशितु येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्तैमे देहानित्यस्योक्तः शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्वभारत ययेनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन्नायम् भूत्वा भविता वा न भूयः अजो नित्यः पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं व्यये नमजमं व्ययं कथं स पुरुषः पार्थकङ्घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय न वानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति न वानि देही नैनं चिन्तन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योयमदाह्योऽयमक्लेद्यो शोष्य एव च नित्यः सर्वगतः स्थाणोरचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयमविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यं वा मन्यसे मृतम् तथापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं मृतस्य च तस्मादपरिहार्येऽर्थेन त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद्वदति तथैव चान्यः आश्चर्यवच्चैनवन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देही नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धि युद्धाश्रेयोऽन्यत्क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेत् त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि तथा स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य च कीर्तिर्मरणादतिरिच्यते भयाद्रणादुपरतं मंस्यन्ते त्वा महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किं हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्षसे महीम् कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जया जयौ ततो युद्धाय युज्यस्व स्व नैवं पापमवाप्स्यसि एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्रिमां शृणु बुद्ध्या युक्तो यया कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतोभयात् व्यवसायात्मिका बुद्धिरेकेह कुरुनन्दन बहुशाखाह्यनन्ताश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त्य विपश्चितः वेदवादरतः प्रार्थनान्यदस्तीति वादिनः कामात्मानः स्वर्गपराजन्मकर्मफलप्रदाम् क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदानिस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गोस्त्वकर्मणि योगस्थक् कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योऽसमो भूत्वा समत्वं योगमुच्यते दूरेण ह्यवरं कर्म बुद्धियोगाद्धनञ्जय ಬುದ್ಧೌ ಶರಣಪಣ ಫಲಹೇತವ ಬುದ್ಧಿಯುಕ್ತೋ ಜಹಾತಿಹ ಉಭೇ ಸುಕೃತುಷ್ಕೃತೆ ತಸ್ಮಾ ಯುಜ್ಯ ಸ್ವಯೋಗ ಸುಕೌಶಲಂ ಇವತ್ತಿಗೆ ಒಟ್ಟು ಐವತ್ತು ಶ್ಲೋಕಗಳು ಆದವು ಮುಂದುವರಿದ ಶ್ಲೋಕಗಳೊಂದಿಗೆ ಮತ್ತೆ ಬರ್ತೇನೆ ಧನ್ಯವಾದಗಳು